देवाः स्वस्ति नः विश्ववेदाः स्वस्ति नस्तारक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु शौखादशवामरुतः वृष्णिर्मातरः शुभं यावानो विदधे सुजगयः अग्निर्जिह्वा मनवः सुरचक्षो विश्वेनो देवा अवसागमयः भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाभिजत्राः ईश्वरेरङ्गे तुष्टुवाः स्वस्ति नो बृहस्पतिर्देहि देवहितं यदायुः सदमिन्द्रो शरदो अनिदेवा यत्र नक्षत्राजरसं तनूनामो त्रसो यत्र पितरो भवन्ति मानो मध्य रिरिखयतायुगन्तो अदन्ति जोहोरन्तमदिति माता स पिता स पुत्रः विश्वे देवा